ॐ स्थिराय नमः। ॐ स्थानवे नमः। ॐ प्रभवे नमः। ॐ भीमाय नमः। ॐ प्रवराय नमः। ॐ वरदाय नमः। ॐ वराय नमः। ॐ सर्वात्मने नमः। ॐ सर्वविख्याताय नमः। ॐ सर्वस्मै नमः। ॐ सर्वकराय नमः। ॐ भवाय नमः। ॐ जटिने नमः। ॐ शर्मिणे नमः। ॐ शिखण्डिने नमः। ॐ सर्वाङ्गाय नमः। ॐ सर्वभावनाय नमः। ॐ हराय नमः। ॐ हरिणाक्षाय नमः। ॐ सर्वभूतहराय नमः। ॐ प्रभवे नमः। ॐ प्रवृत्तये नमः। ॐ निवृत्तये नमः। ॐ नियताय नमः। ॐ शाश्वताय नमः। ॐ ध्रुवाय नमः। ॐ श्मशानवासिने नमः। ॐ भगवते नमः। ॐ कचराय नमः। ॐ गोचराय नमः। ॐ अर्दनाय नमः। ॐ अभिवाद्याय नमः। ॐ महाकर्मणे नमः। ॐ तपस्विने नमः। ॐ भूतभावनाय नमः। ॐ उन्मत्तमेषप्रचन्नाय नमः। ॐ सर्वलोकप्रजापतये नमः। ॐ महारूपाय नमः। ॐ महाकायाय नमः। ॐ वृषरूपाय नमः। ॐ महायशसे नमः। ॐ महात्मने नमः। ॐ सर्वभूतात्मने नमः। ॐ विश्वरूपाय नमः। ॐ महाहनवे नमः। ॐ लोकपालाय नमः। ॐ अन्तर्हितात्मने नमः। ॐ प्रसादाय नमः। ॐ हयगर्दभये नमः। ॐ पवित्राय नमः। ॐ महते नमः। ॐ नियमाय नमः। ॐ नियमाश्रिताय नमः। ॐ सर्वकर्मणे नमः। ॐ स्वयंभूताय नमः। ॐ आदये नमः। ॐ आदिकराय नमः। ॐ निधये नमः। ॐ सहस्राक्षाय नमः। ॐ विशालाक्षाय नमः। ॐ सोमाय नमः। ॐ नक्षत्रसाधकाय नमः। ॐ चन्द्राय नमः। ॐ सूर्याय नमः। ॐ शनये नमः। ॐ केतवे नमः। ॐ ग्रहाय नमः। ॐ ग्रहपतये नमः। ॐ वराय नमः। ॐ अत्रये नमः। ॐ अत्यानमस्कर्ते नमः। ॐ मुगप्राणार्पणाय नमः। ॐ अनगाय नमः। ॐ महातपसे नमः। ॐ घोरतपसे नमः। ॐ अदीनाय नमः। ॐ दीनसाधकाय नमः। ॐ समस्तरकराय नमः। ॐ मन्त्राय नमः। ॐ प्रमाणाय नमः। ॐ परमाय तपसे नमः। ॐ योगिने नमः। ॐ योज्याय नमः। ॐ महाबीजाय नमः। ॐ महारेतसे नमः। ॐ महाबलाय नमः। ॐ सुवर्णरेतसे नमः। ॐ सर्वज्ञाय नमः। ॐ सुबीजाय नमः। ॐ बीजवाहनाय नमः। ॐ दशबाहवे नमः। ॐ अनिमिषाय नमः। ॐ नीलकण्ठाय नमः। ॐ उमापतये नमः। ॐ विश्वरूपाय नमः। ॐ स्वयं श्रेष्ठाय नमः। ॐ बलवीराय नमः। ॐ अबलोगनाय नमः। ॐ गणकर्ते नमः। ॐ गणपतये नमः। ॐ दिग्वाससे नमः। ॐ कामाय नमः। ॐ मन्त्रविदे नमः। ॐ परमाय मन्त्राय नमः। ॐ सर्वभावकराय नमः। ॐ हराय नमः। ॐ कमण्डलुधराय नमः। ॐ धन्विने नमः। ॐ बाणहस्ताय नमः। ॐ कपालवते नमः। ॐ अशनये नमः। ॐ शतग्निने नमः। ॐ खड्गिने नमः। ॐ पट्टिशिने नमः। ॐ आयुधिने नमः। ॐ महते नमः। ॐ स्रुवहस्ताय नमः। ॐ सुरूपाय नमः। ॐ तेजसे नमः। ॐ तेजस्कराय निधये नमः। ॐ उष्णिषिणे नमः। ॐ सुवक्त्राय नमः। ॐ उदग्राय नमः। ॐ विनताय नमः। ॐ दीर्घाय नमः। ॐ हरिकेशाय नमः। ॐ सुतीर्धाय नमः। ॐ कृष्णाय नमः। ॐ शृगालरूपाय नमः। ॐ सिद्धार्थाय नमः। ॐ मुण्डाय नमः। ॐ सर्वशुभङ्कराय नमः। ॐ अजाय नमः। ॐ बहुरूपाय नमः। ॐ गन्धधारिणे नमः। ॐ कपर्दिने नमः। ॐ ऊर्ध्वरेतसे नमः। ॐ ऊर्ध्वलिङ्गाय नमः। ॐ ऊर्ध्वशायिने नमः। ॐ नभस्थलाय नमः। ॐ त्रिजटिने नमः। ॐ क्षीरवाससे नमः। ॐ रुद्राय नमः। ॐ सेनापतये नमः। ॐ विभवे नमः। ॐ आश्चराय नमः। ॐ नक्तञ्चराय नमः। ॐ तिग्ममन्यवे नमः। ॐ सुवर्चसाय नमः। ॐ गजज्ञे नमः। ॐ दैत्यज्ञे नमः। ॐ कालाय नमः। ॐ लोकदात्रे नमः। ॐ गुणाकराय नमः। ॐ सिंहशार्दूलरूपाय नमः। ॐ आर्धचर्माम्बरवृताय नमः। ॐ कालयोगिने नमः। ॐ महानादाय नमः। ॐ सर्वकामाय नमः। ॐ चतुष्पथाय नमः। ॐ निशाचराय नमः। ॐ प्रेतचारिणे नमः। ॐ भूतचारिणे नमः। ॐ महेश्वराय नमः। ॐ बहुभूताय नमः। ॐ बहुधराय नमः। ॐ स्वर्भानवे नमः। ॐ अमिताय नमः। ॐ गतये नमः। ॐ नृत्यप्रियाय नमः। ॐ नित्यनर्ताय नमः। ॐ नर्तकाय नमः। ॐ सर्वलालसाय नमः। ॐ घोराय नमः। ॐ महातपसे नमः। ॐ पाशाय नमः। ॐ नित्याय नमः। ॐ गिरिरुहाय नमः। ॐ नभसे नमः। ॐ सहस्रहस्ताय नमः। ॐ विजयाय नमः। ॐ व्यवसायाय नमः। ॐ अतन्द्रिताय नमः। ॐ अदर्शनाय नमः। ॐ दर्शनात्मने नमः। ॐ यज्ञज्ञे नमः। ॐ कामनाशकाय नमः। ॐ दक्षागपहारिणे नमः। ॐ सुसहाय नमः। ॐ मध्यमाय नमः। ॐ तेजोपहारिणे नमः। ॐ बलग्ने नमः। ॐ मुदिताय नमः। ॐ अर्धाय नमः। ॐ अजिताय नमः। ॐ अवराय नमः। ॐ गम्भीरघोषाय नमः। ॐ गम्भीराय नमः। ॐ गम्भीरबलवाहनाय नमः। ॐ यज्ञोदरूपाय नमः। ॐ यज्ञोदाय नमः। ॐ वृक्षकर्णस्थिताय नमः। ॐ विभवे नमः। ॐ सुतीक्ष्णदशनाय नमः। ॐ महाकायाय नमः। ॐ महाननाय नमः। ॐ विश्वक्सेनाय नमः। ॐ हरये नमः। ॐ यज्ञाय नमः। ॐ संयुगपीडवाहनाय नमः। ॐ तीक्ष्णतापाय नमः। ॐ हर्यश्वाय नमः। ॐ सहायाय नमः। ॐ कर्मकालविदे नमः। ॐ विष्णुप्रसादिताय नमः। ॐ यज्ञाय नमः। ॐ समुद्राय नमः। ॐ बडवामुखाय नमः। ॐ हुताशनसहायाय नमः। ॐ प्रशान्तात्मने नमः। ॐ हुताशनाय नमः। ॐ उग्रतेजसे नमः। ॐ महातेजसे नमः। ॐ जन्याय नमः। ॐ विजयकालविदे नमः। ॐ ज्योतिषामयनाय नमः। ॐ सिद्धये नमः। ॐ सर्वविग्रहाय नमः। ॐ शिखिने नमः। ॐ मुण्डिने नमः। ॐ जटिने नमः। ॐ ज्वलिने नमः। ॐ मूर्तिजाय नमः। ॐ मूर्तजायाय नमः। ॐ बलिने नमः। ॐ वैणविने नमः। ॐ पनविने नमः। ॐ तालिने नमः। ॐ कलिने नमः। ॐ कालकटङ्कटाय नमः। ॐ नक्षत्रविग्रहमतये नमः। ॐ गुणबुद्धये नमः। ॐ लयाय नमः। ॐ अगमाय नमः। ॐ प्रजापतये नमः। ॐ विश्वबाहवे नमः। ॐ विभागाय नमः। ॐ सर्वगाय नमः। ॐ अमुकाय नमः। ॐ विमोचनाय नमः। ॐ सुसरणाय नमः। ॐ हिरण्यकवचोद्भवाय नमः। ॐ मेढ्रजाय नमः। ॐ बलचारिणे नमः। ॐ महीचारिणे नमः। ॐ श्रुताय नमः। ॐ सर्वतुर्यविनोदिने नमः। ॐ सर्वतोद्यपरिग्रहाय नमः। ॐ व्यालरूपाय नमः। ॐ गुहावासिने नमः। ॐ गुहाय नमः। ॐ मालिने नमः। ॐ तरङ्गविदे नमः। ॐ त्रिदशाय नमः। ॐ त्रिकालधृते नमः। ॐ कर्वसर्वबन्धविमोचनाय नमः। ॐ असुरेन्द्राणां बन्धनाय नमः। ॐ युधिशत्रुविनाशनाय नमः। ॐ साङ्ख्यप्रसादाय नमः। ॐ दूर्वाससे नमः। ॐ सर्वसाधिनिषेविताय नमः। ॐ प्रस्कन्दनाय नमः। ॐ यज्ञविभागविदे नमः। ॐ अतुल्याय नमः। ॐ यज्ञविभागविदे नमः। ॐ सर्ववासाय नमः। ॐ सर्वचारिणे नमः। ॐ दुर्वाससे नमः। ॐ वासवाय नमः। ॐ अमराय नमः। ॐ हैमाय नमः। ॐ हेमकराय नमः। ॐ निष्कर्माय नमः। ॐ सर्वदारिणे नमः। ॐ दरोत्तमाय नमः। ॐ लोहिताक्षाय नमः। ॐ माक्षाय नमः। ॐ विजयक्षाय नमः। ॐ विशारदाय नमः। ॐ सङ्ग्रहाय नमः। ॐ निग्रहाय नमः। ॐ कर्ते नमः। ॐ सर्पचीरनिवासनाय नमः। ॐ मुख्याय नमः। ॐ अमुख्याय नमः। ॐ देहाय नमः। ॐ काहलये नमः। ॐ सर्वकामदाय नमः। ॐ सर्वकालप्रसादये नमः। ॐ सुबलाय नमः। ॐ बलरूपधृते नमः। ॐ सर्वकामवराय नमः। ॐ सर्वदाय नमः। ॐ सर्वतोमुखाय नमः। ॐ आकाशनिर्विरूपाय नमः। ॐ निपातिने नमः। ॐ अवशाय नमः। ॐ खगाय नमः। ॐ रौद्ररूपाय नमः। ॐ अंशवे नमः। ॐ आदित्याय नमः। ॐ बहुरश्मये नमः। ॐ सुवर्चसिने नमः। ॐ वसुवेगाय नमः। ॐ महावेगाय नमः। ॐ मनोवेगाय नमः। ॐ निशाचराय नमः। ॐ सर्ववासिने नमः। ॐ श्रियावासिने नमः। ॐ उपदेशकराय नमः। ॐ अकाराय नमः। ॐ मुनये नमः। ॐ आत्मनिरालोकाय नमः। ॐ संभज्ञाय नमः। ॐ सहस्रदाय नमः। ॐ पक्षिणे नमः। ॐ पक्षरूपाय नमः। ॐ अतिदीप्ताय नमः। ॐ विशां पतये नमः। ॐ उन्मादाय नमः। ॐ मदनाय नमः। ॐ कामाय नमः। ॐ अश्वत्थामाय नमः। ॐ अर्धकराय नमः। ॐ यशसे नमः। ॐ वामदेवाय नमः। ॐ वामाय नमः। ॐ प्राचे नमः। ॐ दक्षिणाय नमः। ॐ वामनाय नमः। ॐ सिद्धयोगिने नमः। ॐ महर्षये नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धसाधकाय नमः। ॐ भिक्षवे नमः। ॐ भिक्षुरूपाय नमः। ॐ विपनाय नमः। ॐ मृदवे नमः। ॐ अव्यवाय नमः। ॐ महासेनाय नमः। ॐ विशाखाय नमः। ॐ षष्टिभागाय नमः। ॐ गवाम्पतये नमः। ॐ वज्रहस्ताय नमः। ॐ विष्कम्बिने नमः। ॐ चमूस्तम्भनाय नमः। ॐ वृत्तावृत्तकराय नमः। ॐ तालाय नमः। ॐ मदवे नमः। ॐ मधुकलोचनाय नमः। ॐ वाचस्पत्याय नमः। ॐ वाजसेनाय नमः। ॐ नित्यमाश्रितपूजिताय नमः। ॐ ब्रह्मचारिणे नमः। ॐ लोकचारिणे नमः। ॐ सर्वचारिणे नमः। ॐ विचारविदे नमः। ॐ ईशानाय नमः। ॐ ईश्वराय नमः। ॐ कालाय नमः। ॐ निशाचारिणे नमः। ॐ पिनाकभृते नमः। ॐ निमित्तस्थाय नमः। ॐ निमित्ताय नमः। ॐ नन्दये नमः। ॐ नन्दिकराय नमः। ॐ हरये नमः। ॐ नन्दीश्वराय नमः। ॐ नन्दिने नमः। ॐ नन्दनाय नमः। ॐ नन्दिवर्धनाय नमः। ॐ भगहारिणे नमः। ॐ निहन्त्रे नमः। ॐ कलाय नमः। ॐ ब्रह्मणे नमः। ॐ पितामहाय नमः। ॐ चतुर्मुखाय नमः। ॐ महालिङ्गाय नमः। ॐ चारुलिङ्गाय नमः। ॐ लिङ्गाध्यक्षाय नमः। ॐ सुराध्यक्षाय नमः। ॐ योगाध्यक्षाय नमः। ॐ युगावहाय नमः। ॐ बीजाध्यक्षाय नमः। ॐ बीजकर्त्रे नमः। ॐ आध्यात्मानुगताय नमः। ॐ बलाय नमः। ॐ इतिहासाय नमः। ॐ सकल्पाय नमः। ॐ गौतमाय नमः। ॐ निशाकराय नमः। ॐ दम्बाय नमः। ॐ अदम्बाय नमः। ॐ वैदम्बाय नमः। ॐ वश्याय नमः। ॐ वशकराय नमः। ॐ कलये नमः। ॐ लोककर्त्ये नमः। ॐ पशुपतये नमः। ॐ महाकर्त्रे नमः। ॐ अनौषधाय नमः। ॐ अक्षराय नमः। ॐ परमाय ब्रह्मणे नमः। ॐ बलवते नमः। ॐ शक्राय नमः। ॐ नित्यै नमः। ॐ अनित्यै नमः। ॐ शुद्धात्मने नमः। ॐ शुद्धाय नमः। ॐ मान्याय नमः। ॐ गतागताय नमः। ॐ बहुप्रसादाय नमः। ॐ सुस्वप्नाय नमः। ॐ दर्पणाय नमः। ॐ अमित्रजिते नमः। ॐ वेदकाराय नमः। ॐ मन्त्रकाराय नमः। ॐ विदुषे नमः। ॐ समरमर्दनाय नमः। ॐ महामेघनिवासिने नमः। ॐ महाघोराय नमः। ॐ वशिने नमः। ॐ कराय नमः। ॐ अग्निज्वालाय नमः। ॐ महाज्वालाय नमः। ॐ अतिधूम्राय नमः। ॐ हुताय नमः। ॐ हविषे नमः। ॐ भूषणाय नमः। ॐ शङ्कराय नमः। ॐ नित्यं वर्चस्विने नमः। ॐ धूमकेतनाय नमः। ॐ नीलाय नमः। ॐ अङ्गलुब्धाय नमः। ॐ शोभनाय नमः। ॐ निरवग्रहाय नमः। ॐ स्वस्तिदाय नमः। ॐ स्वस्तिभावाय नमः। ॐ भागिने नमः। ॐ भागकराय नमः। ॐ लघवे नमः। ॐ उस्तङ्गाय नमः। ॐ महङ्गाय नमः। ॐ महागर्भपरायणाय नमः। ॐ कृष्णवर्णाय नमः। ॐ सुवर्णाय नमः। ॐ सर्वदेहिनाम् इन्द्रियाय नमः। ॐ महापादाय नमः। ॐ महाहस्ताय नमः। ॐ महाकायाय नमः। ॐ महायशसे नमः। ॐ महामूर्ध्वे नमः। ॐ महामात्राय नमः। ॐ महानेत्राय नमः। ॐ निशालयाय नमः। ॐ महान्तकायाय नमः। ॐ महाकर्णाय नमः। ॐ महोष्टाय नमः। ॐ महाहनवे नमः। ॐ महानासाय नमः। ॐ महाकम्बवे नमः। ॐ महाग्रीवाय नमः। ॐ श्मशानबाजे नमः। ॐ महावक्षसे नमः। ॐ महोरस्काय नमः। ॐ अन्तरात्मने नमः। ॐ मृगालयाय नमः। ॐ लम्बनाय नमः। ॐ लम्बितोष्टाय नमः। ॐ महामायाय नमः। ॐ पयोनिधये नमः। ॐ महादन्ताय नमः। ॐ महादृष्टाय नमः। ॐ महाजिह्वाय नमः। ॐ महामुखाय नमः। ॐ महानकाय नमः। ॐ महारोमाय नमः। ॐ महाकोशाय नमः। ॐ महाजटाय नमः। ॐ प्रसन्नाय नमः। ॐ प्रसादाय नमः। ॐ प्रत्ययाय नमः। ॐ गिरिसाधनाय नमः। ॐ स्नेहनाय नमः। ॐ अस्नेहनाय नमः। ॐ अजिताय नमः। ॐ महामुनये नमः। ॐ वृक्षाकाराय नमः। ॐ वृक्षकेतवे नमः। ॐ अनलाय नमः। ॐ वायुवाहनाय नमः। ॐ गण्डलिने नमः। ॐ मेरुदाम्ने नमः। ॐ देवाधिपतये नमः। ॐ अधर्वशीर्षाय नमः। ॐ सामास्याय नमः। ॐ भुक्तहस्त्रमितेक्षणाय नमः। ॐ यजुःपादभुजाय नमः। ॐ गुह्याय नमः। ॐ प्रकाशाय नमः। ॐ जङ्गमाय नमः। ॐ अमोघार्धाय नमः। ॐ प्रसादाय नमः। ॐ अभिगम्याय नमः। ॐ सुदर्शनाय नमः। ॐ उपकाराय नमः। ॐ प्रियाय नमः। ॐ सर्वाय नमः। ॐ कनकाय नमः। ॐ कञ्चनच्छवये नमः। ॐ नाभये नमः। ॐ नन्दिकराय नमः। ॐ भावाय नमः। ॐ पुष्करस्थापतये नमः। ॐ स्थिराय नमः। ॐ द्वादशाय नमः। ॐ त्रासनाय नमः। ॐ आद्याय नमः। ॐ यज्ञाय नमः। ॐ यज्ञसमाहिताय नमः। ॐ नक्तं नमः। ॐ कलये नमः। ॐ कालाय नमः। ॐ मकराय नमः। ॐ कालपूजिताय नमः। ॐ सगनाय नमः। ॐ गणकाराय नमः। ॐ भूतवाहनसारथये नमः। ॐ भस्मशयाय नमः। ॐ भस्मगोप्त्रे नमः। ॐ भस्मभूताय नमः। ॐ तरवे नमः। ॐ गणाय नमः। ॐ लोकपालाय नमः। ॐ अलोकाय नमः। ॐ महात्मने नमः। ॐ सर्वपूजिताय नमः। ॐ शुक्लाय नमः। ॐ त्रिशुक्लाय नमः। ॐ सम्पन्नाय नमः। ॐ शुचये नमः। ॐ भूतनिषेविताय नमः। ॐ आश्रमस्थाय नमः। ॐ क्रियावस्थाय नमः। ॐ विश्वकर्ममतये नमः। ॐ वराय नमः। ॐ विशालशाखाय नमः। ॐ ताम्रोष्टाय नमः। ॐ अम्बुजालाय नमः। ॐ सुनिश्चलाय नमः। ॐ कपिलाय नमः। ॐ कपीशाय नमः। ॐ शुक्लाय नमः। ॐ आयुषे नमः। ॐ पराय नमः। ॐ अपराय नमः। ॐ गन्धर्वाय नमः। ॐ अदितये नमः। ॐ तार्क्षाय नमः। ॐ सुविज्ञेयाय नमः। ॐ सुशारदाय नमः। ॐ परश्वदायुधाय नमः। ॐ देवाय नमः। ॐ अनुकारिणे नमः। ॐ सुबान्धवाय नमः। ॐ तुम्बवीनाय नमः। ॐ महाक्रोधाय नमः। ॐ ऊर्ध्वरेतसे नमः। ॐ जलेशयाय नमः। ॐ उग्राय नमः। ॐ वशङ्कराय नमः। ॐ वंशाय नमः। ॐ वंशनादाय नमः। ॐ अनिन्दिताय नमः। ॐ सर्वाङ्गरूपाय नमः। ॐ मायाविने नमः। ॐ सुहृदाय नमः। ॐ अनिलाय नमः। ॐ अनलाय नमः। ॐ बन्धनाय नमः। ॐ बन्धकर्ते नमः। ॐ सुबन्धनविमोचनाय नमः। ॐ सयज्ञारये नमः। ॐ सकामारये नमः। ॐ महादंष्ट्राय नमः। ॐ महायुधाय नमः। ॐ बहुधानिन्दिताय नमः। ॐ शर्वाय नमः। ॐ शङ्कराय नमः। ॐ शङ्कराय नमः। ॐ अदनाय नमः। ॐ अमरेशाय नमः। ॐ महादेवाय नमः। ॐ विश्वदेवाय नमः। ॐ सुरारिग्ने नमः। ॐ अहिर्बुद्ध्राय नमः। ॐ अनिलाभाय नमः। ॐ चेकितानाय नमः। ॐ हविषे नमः। ॐ अजैकपाते नमः। ॐ कापालिने नमः। ॐ त्रिशङ्कवे नमः। ॐ अजिताय नमः। ॐ शिवाय नमः। ॐ धन्वन्तरये नमः। ॐ धूमकेतवे नमः। ॐ स्कन्दाय नमः। ॐ वैश्रवणाय नमः। ॐ दात्रे नमः। ॐ शक्राय नमः। ॐ विष्णवे नमः। ॐ मित्राय नमः। ॐ त्वस्ते नमः। ॐ ध्रुवाय नमः। ॐ धराय नमः। ॐ प्रभावाय नमः। ॐ सर्वाङ्गाय वायवे नमः। ॐ अर्यम्णे नमः। ॐ सवित्रे नमः। ॐ रवये नमः। ॐ भुषङ्गवे नमः। ॐ विधात्रे नमः। ॐ मान्दात्रे नमः। ॐ भूतभावनाय नमः। ॐ विभवे नमः। ॐ वर्णविभाविने नमः। ॐ सर्वकामगुणावाहाय नमः। ॐ पद्मनाभाय नमः। ॐ महागर्भाय नमः। ॐ चन्द्रवक्त्राय नमः। ॐ अनिलाय नमः। ॐ अनलाय नमः। ॐ बलवते नमः। ॐ उपशान्ताय नमः। ॐ पुराणाय नमः। ॐ पुण्यचंशवे नमः। ॐ ये नमः। ॐ कुरुकर्ते नमः। ॐ कुरुवासिने नमः। ॐ कुरुभूताय नमः। ॐ गुणौषधाय नमः। ॐ सर्वाशयाय नमः। ॐ दर्भचारिणे नमः। ॐ सर्वेषं प्राणिनां पतये नमः। ॐ देवदेवाय नमः। ॐ सुखासक्ताय नमः। ॐ सते नमः। ॐ असते नमः। ॐ सर्वरत्नविदे नमः। ॐ कैलासगिरिवासिने नमः। ॐ हिमवद्गिरिसंश्रयाय नमः। ॐ कूलहारिणे नमः। ॐ कुलकर्ते नमः। ॐ बहुविद्याय नमः। ॐ बहुप्रदाय नमः। ॐ वनिजाय नमः। ॐ वर्धकिने नमः। ॐ वृक्षाय नमः। ॐ वकिलाय नमः। ॐ चन्दनाय नमः। ॐ छदाय नमः। ॐ सारग्रीवाय नमः। ॐ महाजत्रवे नमः। ॐ अलोलाय नमः। ॐ महौषधाय नमः। ॐ सिद्धार्थकारिणे नमः। ॐ सिद्धार्थच्छन्दो वाक्यरुणोत्तराय नमः। ॐ सिंहनादाय नमः। ॐ सिंहदंष्ट्राय नमः। ॐ सिंहगाय नमः। ॐ सिंहवाहनाय नमः। ॐ प्रभावात्मने नमः। ॐ जगत्कालस्थालाय नमः। ॐ लोकहिताय नमः। ॐ तरवे नमः। ॐ सारङ्गाय नमः। ॐ नवचक्राङ्गाय नमः। ॐ केतुमालिने नमः। ॐ सभावनाय नमः। ॐ भूतालयाय नमः। ॐ भूतपतये नमः। ॐ अहोरात्राय नमः। ॐ अनिन्दिताय नमः। ॐ सर्वभूतानां वाहित्रे नमः। ॐ निलयाय नमः। ॐ विभवे नमः। ॐ भवाय नमः। ॐ अमोघाय नमः। ॐ संयताय नमः। ॐ अश्वाय नमः। ॐ भोजनाय नमः। ॐ प्राणधारणाय नमः। ॐ धृतिमते नमः। ॐ मतिमते नमः। ॐ दक्षाय नमः। ॐ सत्कृताय नमः। ॐ युगाधिपाय नमः। ॐ गोपालये नमः। ॐ गोपतये नमः। ॐ ग्रामाय नमः। ॐ गोचर्मवसनाय नमः। ॐ हरये नमः। ॐ हिरण्यबाहवे नमः। ॐ प्रवेशिनां गृहपालाय नमः। ॐ प्रकृष्टारये नमः। ॐ महाहर्षाय नमः। ॐ जितकामाय नमः। ॐ जितेन्द्रियाय नमः। ॐ गान्धाराय नमः। ॐ सुवासाय नमः। ॐ तपःसक्ताय नमः। ॐ व्रतये नमः। ॐ नराय नमः। ॐ महागीताय नमः। ॐ महानुत्याय नमः। ॐ अप्सरोगणसेविताय नमः। ॐ महाकेतवे नमः। ॐ महादातवे नमः। ॐ नैकसानुचराय नमः। ॐ शलाय नमः। ॐ आवेदनीयाय नमः। ॐ आदेशाय नमः। ॐ सर्वगन्धसुखाहावाय नमः। ॐ तोरणाय नमः। ॐ तारणाय नमः। ॐ वाताय नमः। ॐ परिदीने नमः। ॐ पतिकेचराय नमः। ॐ संयोगाय वर्धनाय नमः। ॐ वृद्धाय नमः। ॐ अतिवृद्धाय नमः। ॐ गुणाधिकाय नमः। ॐ नित्यमात्मसहायाय नमः। ॐ देवासुरपतये नमः। ॐ पतये नमः। ॐ युक्ताय नमः। ॐ युक्तबाहवे नमः। ॐ दिवि सुपर्णो देवाय नमः। ॐ आषाढाय नमः। ॐ सुषाढाय नमः। ॐ ध्रुवाय नमः। ॐ हरिणाय नमः। ॐ हराय नमः। ॐ आवर्तमानेवोऽभ्यवपुषे नमः। ॐ वसुश्रेष्ठाय नमः। ॐ महापदाय नमः। ॐ शिरोहारिणे नमः। ॐ सर्वलक्षणलक्षिताय नमः। ॐ अक्षायरतयोगिने नमः। ॐ सर्वयोगिने नमः। ॐ महाबलाय नमः। ॐ समाम्नायाय नमः। ॐ अस्माम्नायाय नमः। ॐ तीर्थदेवाय नमः। ॐ महारथाय नमः। ॐ निर्जीवाय नमः। ॐ जीवनाय नमः। ॐ मन्त्राय नमः। ॐ सुभाक्षाय नमः। ॐ बहुकर्कशाय नमः। ॐ रत्नप्रभूताय नमः। ॐ रत्नाङ्गाय नमः। ॐ महार्णवनिपानविदे नमः। ॐ मूलाय नमः। ॐ विशालाय नमः। ॐ अमृताय नमः। ॐ व्यक्ताव्यक्त्याय नमः। ॐ तपोनिधये नमः। ॐ आरोहणाय नमः। ॐ अधिरोहाय नमः। ॐ शीलधारिणे नमः। ॐ महायशसे नमः। ॐ सेनाकल्पाय नमः। ॐ महाकल्पाय नमः। ॐ योगाय नमः। ॐ युगकराय नमः। ॐ हरये नमः। ॐ युगरूपाय नमः। ॐ महारूपाय नमः। ॐ महानागहनाय नमः। ॐ वदाय नमः। ॐ न्यायनिर्वपनाय नमः। ॐ पादाय नमः। ॐ पण्डिताय नमः। ॐ अचलोपमाय नमः। ॐ बहुमालाय नमः। ॐ महामालाय नमः। ॐ शशिने हरसुलोचनाय नमः। ॐ विस्ताराय लवणाय कूपाय नमः। ॐ त्रियुगाय नमः। ॐ सफलोदयाय नमः। ॐ त्रिलोचनाय नमः। ॐ विषान्नाङ्गाय नमः। ॐ मणिविद्दाय नमः। ॐ जटाधराय नमः। ॐ बिन्दवे नमः। ॐ विसर्गाय नमः। ॐ सुमुखाय नमः। ॐ शराय नमः। ॐ सर्वायुधाय नमः। ॐ सहाय नमः। ॐ निवेदनाय नमः। ॐ सुखाजाताय नमः। ॐ सुगन्धाराय नमः। ॐ महाधनुषे नमः। ॐ गन्धपालिने भगवते नमः। ॐ सर्वकर्माणाम् उत्थानाय नमः। ॐ मन्दानाय बहुलवायवे नमः। ॐ सकलाय नमः। ॐ सर्वलोचनाय नमः। ॐ तलस्थलाय नमः। ॐ करस्थालिने नमः। ॐ ऊर्ध्वसंहरणाय नमः। ॐ महते नमः। ॐ चित्राय नमः। ॐ सुचित्राय नमः। ॐ विरव्यातलोकाय नमः। ॐ सर्वाश्रयाय क्रमाय नमः। ॐ मुण्डाय नमः। ॐ विरूपाय नमः। ॐ विकृताय नमः। ॐ दण्डिने नमः। ॐ कुण्डिने नमः। ॐ विकुर्वनाय नमः। ॐ हर्यक्षाय नमः। ॐ ककुबाय नमः। ॐ वज्रिणे नमः। ॐ शतजिह्वाय नमः। ॐ सहस्रपादे नमः। ॐ सहस्रमूर्ध्ने नमः। देवेन्द्राय सर्वदेवमयाय नमः। ॐ गुरवे नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वाङ्गाय नमः। ॐ शरण्याय नमः। ॐ सर्वलोककृते नमः। ॐ पवित्राय नमः। ॐ त्रिककुडे मन्त्राय नमः। ॐ कनिष्ठाय नमः। ॐ कृष्णपिङ्गलाय नमः। ॐ ब्रह्मदण्डविनिर्मात्म्रे नमः। ॐ शतग्निपाशशक्तिमते नमः। ॐ पद्मगर्भाय नमः। ॐ महागर्भाय नमः। ॐ ब्रह्मगर्भाय नमः। ॐ जलोद्भवाय नमः। ॐ गभस्तये नमः। ॐ ब्रह्मकृते नमः। ॐ ब्रह्मिणे नमः। ॐ ब्रह्मविदे नमः। ॐ ब्राह्मणाय नमः। ॐ गतये नमः। ॐ अनन्तरूपाय नमः। ॐ नैकात्मने नमः। ॐ स्वयम्भुवतिग्मतेजसे नमः। ॐ ऊर्ध्वगात्मने नमः। ॐ पशुपतये नमः। ॐ वातरंहाय नमः। ॐ मनोजवाय नमः। ॐ चन्दनिने नमः। ॐ पद्मनालाग्राय नमः। ॐ सुरभ्युत्तरणाय नमः। ॐ नराय नमः। ॐ कर्णिकारमहास्वग्रिणे नमः। ॐ नीलमौलये नमः। ॐ पिनाकधृते नमः। ॐ उमापतये नमः। ॐ उमाकान्ताय नमः। ॐ जाह्नवीभृते नमः। ॐ उमादवाय नमः। ॐ वराय वराहाय नमः। ॐ वरदाय नमः। ॐ वरेण्याय नमः। ॐ सुमहास्वनाय नमः। ॐ महाप्रसादाय नमः। ॐ दमनाय नमः। ॐ शत्रुघ्ने नमः। ॐ श्वेतपिङ्गलाय नमः। ॐ प्रीतात्मने नमः। ॐ परमात्मने नमः। ॐ प्रयतात्मने नमः। ॐ प्रदानधृते नमः। ॐ सर्वपार्श्वमुखाय नमः। ॐ त्रक्ष्याय नमः। ॐ धर्मसाधारणोवराय नमः। ॐ चराचरात्मने नमः। ॐ सूक्ष्मात्मने नमः। ॐ अमृताय गोवृषेश्वराय नमः। ॐ सादर्श्यये नमः। ॐ वसुरादित्याय नमः। ॐ विवस्वते समितामृत्याय नमः। ॐ व्यासाय नमः। ॐ स्वर्गाय सुसंक्षेपाय विस्तराय नमः। ॐ पर्यायो नराय नमः। ॐ ऋतवे नमः। ॐ संवत्सराय नमः। ॐ मासाय नमः। ॐ पक्षाय नमः। ॐ संख्यासमापनाय नमः। ॐ कलाभ्यो नमः। ॐ काष्ठाभ्यो नमः। ॐ लवेभ्यो नमः। ॐ मात्राभ्यो नमः। ॐ मुहूर्ताः क्षपोभ्यो नमः। ॐ क्षणेभ्यो नमः। ॐ विश्वक्षेत्राय नमः। ॐ प्रजाबीजाय नमः। ॐ लिङ्गाय नमः। ॐ आद्याय निर्गमाय नमः। ॐ सते नमः। ॐ असते नमः। ॐ व्यक्ताय नमः। ॐ अव्यक्ताय नमः। ॐ पित्रे नमः। ॐ मात्रे नमः। ॐ पितामहाय नमः। ॐ स्वर्गद्वाराय नमः। ॐ प्रजाद्वाराय नमः। ॐ मोक्षद्वाराय नमः। ॐ त्रिविष्णपाय नमः। ॐ निर्वाणाय नमः। ॐ प्लादनाय नमः। ॐ ब्रह्मलोकाय नमः। ॐ परायै गत्यै नमः। ॐ देवासुरविनिर्मात्रे नमः। ॐ देवासुरपरायणाय नमः। ॐ देवासुरगुरवे नमः। ॐ देवाय नमः। ॐ देवासुरनमस्कृताय नमः। ॐ देवासुरमहामात्राय नमः। ॐ देवासुरगणाश्रयाय नमः। ॐ देवासुरगणाध्यक्षाय नमः। ॐ देवासुरगणाङ्गृण्यै नमः। ॐ देवातिदेवाय नमः। ॐ देवर्षये नमः। ॐ देवासुरवरप्रदाय नमः। ॐ देवासुरेश्वराय नमः। ॐ विश्वाय नमः। ॐ देवासुरमहेश्वराय नमः। ॐ सर्वदेवमयाय नमः। ॐ अचिन्त्याय नमः। ॐ देवतात्मने नमः। ॐ आत्मसम्भवाय नमः। ॐ उद्भिदे नमः। ॐ त्रिविक्रमाय नमः। ॐ वैद्याय नमः। ॐ विरजाय नमः। ॐ नीरजाय नमः। ॐ अमराय नमः। ॐ ईज्याय नमः। ॐ हस्तीश्वराय नमः। ॐ व्यग्राय नमः। ॐ देवसिंहाय नमः। ॐ नरऋषभाय नमः। ॐ विबुधाय नमः। ॐ अग्रवराय नमः। ॐ सूक्ष्माय नमः। ॐ सर्वदेवाय नमः। ॐ तपोमयाय नमः। ॐ सुयुक्ताय नमः। ॐ शिबनाय नमः। ॐ वज्रिणे नमः। ॐ प्रासानां प्रभवाय नमः। ॐ अव्ययाय नमः। ॐ गुहाय नमः। ॐ कान्ताय नमः। ॐ निजाय सर्गाय नमः। ॐ पवित्राय नमः। ॐ सर्वपावनाय नमः। ॐ शृङ्गिने नमः। ॐ शृङ्गप्रियाय नमः। ॐ बभ्रुवे नमः। ॐ राजराजाय नमः। ॐ निरामयाय नमः। ॐ अविरामाय नमः। ॐ सुरगणाय नमः। ॐ विरामाय नमः। ॐ सर्वसाधनाय नमः। ॐ ललाटाक्षाय नमः। ॐ विश्वदेवाय नमः। ॐ हरिणाय नमः। ॐ ब्रह्मवर्चसाय नमः। ॐ स्थावराणां पतये नमः। ॐ नियमेन्द्रियवर्धनाय नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धभूतार्थाय नमः। ॐ अचिन्त्याय नमः। ॐ सत्यव्रताय नमः। ॐ शुचये नमः। ॐ व्रताधिपाय नमः। ॐ परस्मै नमः। ॐ ब्रह्मणे नमः। ॐ भक्तानां परमायै गतये नमः। ॐ विमुक्ताय नमः। ॐ मुक्ततेजसे नमः। ॐ श्रीमते नमः। ॐ श्रीवर्धनाय नमः। ॐ जगते नमः। इति शिवसहस्रनामावलिः शिवार्पणम्। ॐ तत्सत्।